वेल्कम् टु दैवास् दैविकम् श्री आञ्जनेय अष्टोत्तरशतनामस्तोत्रम् आञ्जनेयो महावीरो हनुमान्मारुतात्मजः तत्त्वज्ञानप्रतसीता देवीमुद्राप्रदायकः अशोकवनिकाचेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्व लोकचारी पारिजातदृमूलस्तस् सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कबीश्वरो महाकायस् सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत् प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलधीप्तिमान् सञ्चलद्वालसन्नद्धलम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाभन्धमोच्चकः सागरोत्तारगः प्राज्ञो रामदूतः प्रताभवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः करो प्रियको दशग्रीवकुलाक लक्ष्मण प्राणदाता वज्रकायो महाद्युति चिरंजीवी राम भक्तो भक्त दैत्यकार्यतक अक्षंता कांचनाभ पंचवक्ो महात लङ्किनीभञ्जनश्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महीरावनमर्दनः स्फटिकाभोवागदीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढवृतः कालनेमि प्रमदनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसान्तात्मा शतकण्ठमदापहृत् योगी रामकतालोलस्सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनको रुद्रवीर्यसमुद्भवः ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीरामपादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामोऽष्टोत्तरं शतं यः पटे नित्यं सर्वान् कामान् इति श्रीमदाञ्जनेयाष्टोत्तरशतनामस्तोत्रम्